श्रीमद् द्वितीय अध्याय। इस अध्याय के शुरू करने से पहले मैं भगवान को प्रणाम करती हूँ और उनसे प्रार्थना करती हूँ कि वो मुझे इतनी शक्ति दें कि मैं इसको पढ़ सकूं। तम तथा कृपया विष्टम अश्रुपूर्ण कुलेक्षणम विषीदन्तम इदं वाक्यम उवाच मधुसूदन। कुतत्सत्त्वाकसमलिदं विषये समुपस्थितम् अनार्ये जुष्टं स्वर्गम् अपकीर्तिम् अर्जुन। कैवल्यं मासमगमे पार्थ न एतत् ययुध्यपते क्षुद्रं हृदय दौर्बल्यं त्यक्तो उत्तिष्ठ परन्तप। कथं भीष्मं संख्ये द्रोणं च मधुसूदन ईशुभिः प्रतियोत्स्यामि पूजाहारी वरुसूदन। गुरून् हत्वा हि महानुभावा न श्रेयो भोक्तुं भक्ष्यं पह्यं लोके हत्वाथ कामस्तु गुरुनिह। भुञ्जीथा भोगान् रुधिर प्रदग्धिवान् न च एद्विधा कतरन्यो गर्यो यदा जयेम यदि वा नो जयेयु। यानेव हत्वा न जिजीविषां स्ते एव स्थिता परमुखे धार्तराष्ट्रा। कापरणय दोषोपहत स्वभावः पृच्छामि त्वां धर्म सम्मूढा चेता। यच्छ्रेयं स्यान्निश्चितं ब्रूहि तन्मे शिष्यस्तेऽहं साधीमा त्वां प्रपन्नम्। न हि प्रपश्यामि ममापनुधा दैत्यचोक्कं शोषण इन्द्रियाणाम् अवाप्य भूमावसम्पन्न समृद्ध राज्यं सुराणाम् अपि चाधिपत्यम्। एवमुक्ता ऋषिकेशः गुडाकेशः परन्तपः न योतशीति गोविन्दमुक्त्वा तूष्णीं बभूव। तमुवाच ऋषिकेशं प्रसन्नः भारत सेनायोरुभयोर्मध्ये विषीदन्तम् इदं वच। ऐशोच्चान्वशोचस्तौ प्रज्ञावादांश्च भाषसे गतासून अगतासूनश्च न शोचन्ति पंडिता। न त्वेवाहं जातु नाशं न त्वं नेमे जनाधिपा न च एवं न भविष्यामः सर्वे वयमतः परम्। देहिनो अस्मिन् यथा देहे कौमार्यं यौवनं जरा तथा देहान्तरप्राप्ति अधीरस्तत्र न मुह्यन्ति। मात्रा स्पर्शास्तु कौन्तेय शीतोष्ण सुख दुःख सदा आगामि पायानो अनित्या शतांसित आगाम अपाय अनित्यो शतांसि सितचिति स्वभारत। न हि वेतयन्ते पुरुषं पुरुषपुरुषर्भे
सम दुख सुखम धीरम सो अमृतत्वाय कल्पते। ना सतो विद्यतो भावो ना भावो विद्यतो सते। उभयोरपि दृष्टो अंत सत्व न यो सत्व तत्व दर्शति। अविनाशी तु तद्धिद्धि येनं सर्वम् इदं ततं। विनाशं वै शासस्य न कश्चित् तुमकहर्ति। अन्तेवन्ते इमे देहा नित्यस्योक्ता शरीरिणम्। अनाशिनो अप्रमेयस्य तस्मादधूतस्य भारत। ये एनं वेति अन्तारं यश्चैन मन्यते हतम्। उभौतो न विजानीतो नायं हन्ति न हन्यते। न जायते न म्रियते वा कदाचिन्नाय भूत्वा भविता वा न भूय। अजो नित्य शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। वेदाविनाशिनं नित्यं ये एनं जम्यवह्यं। कथमं स पुरुषं पार्थ कथं घातयति हन्तिकम्। वसांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरो अपराणि। तथा शरीराणि विहाय जीर्ण नयानि संयति नवानि देहि। नैनं छिदन्ति शास्त्राणि नैनं दहति पावक। न च एनं क्लेदयन्तापो न शोषयति मारुत। अच्छेदो अप्ययादो अहमो अयं क्लेदो अशोषस्य एव च। नित्यं सर्वगतः स्थाणुरचलो अयं सनातन। अव्यक्तो अयम् अचिन्त्यो अयं अविकार्यो अयम् उच्यते। तस्मादेवं विदित्वैनं नानुशोचितुम् अर्हसि। अथ च एनं नित्यजातं नित्यं वा मन्यसे मृतं। तथापि त्वं महाबाहो न एनं शोचितुम् अर्हसि। जातस्य हि ध्रुवो मृत्युः ध्रुवो जन्ममृतस्य च। तस्माद् परिहारिण्याय अर्थे न त्वं शोचितुम् अर्हसि। अव्यक्तादीनि भूतानि व्यक्तमदानि भारत। अव्यक्तनिधनान्येव तत्र का परिदेवेन। आश्चर्यवत् पश्यति कश्चित् देनम् आश्चर्यवद् ददति। तथैव च अन्य आश्चर्यवच्चैनमन्य शृणोति। श्रुत्वामापनेन वेदौ न चैव कश्चित्। देहि नित्यं वध्योऽयं देहे सर्वस्य भारत। तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्ममपि चावेक्षं न विकम्पितुम् अर्हसि। धर्मार्थे युद्धाश्रयो अन्यत् क्षत्रियस्य न विद्यते। यदृच्छया चोपन्नं स्वर्गद्वारं
पाव्रतं सुखिने क्षत्रिया पार्थं लभन्ते युद्धमीदृश्य अथ चेतो इमं धर्मं संग्रामं न करिष्यसि तत्सो धर्मं कीर्तिं च हित्वा पापं वाप्यसि अकीर्ति च अपि भूतानि कथयिष्यन्ति ते अव्ययाम् संभावितस्य च कीर्ति मरणादि अतिरच्यते भयद्राणादुपरन्तं मंसयन्ते त्वां महारथा येषां च त्वं बहुमतो भूत्वा यास्यसि लाघवम् अवाच्यवादांश्च बहून् वदिष्यति तवाहित निन्दस्तत्त्वं सामर्थ्यं ततो दुःखतरं नो किमु हतो वा प्राप्यसि स्वर्गं जित्वा त्वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चय सुखदुःखे समे कृत्वा लाभो लाभौ जया जयो ततो युद्धाय युज्यस्व नैवं पापं वाप्यसि एषा ते अभिहिता सांख्ययोगे बुद्धिर्योगे त्मा शृणु बुद्धया युक्तो यथा पार्थ कर्मबन्धं प्रहास्यसि नेहाभिक्रमाणोऽस्ति प्रत्यवायो न विद्यते स्वल्पमस्य धर्मार्थस्य त्रायतो महतो भयात् व्यवसायात्मिका बुद्धिरेक कुरु नन्दन भवशाखा हन्तांश्च बुद्धयो अव्यवसायिनाम् यामिमा पुष्पिता वाचं प्रवदन्त विपरश्चित् वेदवादरता पार्थ न अन्यदस्तीतिवादिन कामात्मानं स्वर्गपरा जन्म कर्म फलप्रदानं क्रियाविशेषबहुला भोगैश्वर्यं गति भोगैश्वर्ये प्रसक्तमना ते हृदयचेतसां व्यवसायात्मिका बुद्धि समाधौ न विधीयते त्रैगुणे विषया वेद निस्त्रैगुणो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेम आत्मवान् यावनार्थोदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानत कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुर्मा ते संगोऽस्तु कर्मणि योगस्कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्धयो समो भूत्वा समत्वं योगे उच्यते दूरेण ह्रावरं करं बुद्धियोगात् धनञ्जय बुद्धो शरणम् इच्छकृपाणफलमेव बुद्धिर्युक्तो जहाति हि उभे सुकृतदुष्कृते तस्मादोघायुज्यस्व योगकर्मसु कुशलम् कर्मज बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिण जन्म बन्धन विनुर्मुक्ता पदं गच्छत्ययमानयस्य
यदा ते मोहकलीलं बुद्धित्वरतितरिष्यति तदा गन्तासि निर्वेद श्रोतश्च श्रुतश्च च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धिस्तदा योगं वाप्यसि स्थितप्रज्ञाभासा समाधिसत्स्य केशव स्थितज्ञ की प्रभासेत किमासीत वर्जेत किम प्रजाहाति यदा कामान् सर्वान् पार्थ मनोगतान् आत्मन्येवात्मना तुष्टं स्थितप्रज्ञो उच्यते दुःखेषु नुद्विग्नमना सुखेषु विकृतस्पृह वीतरागभयक्रोध स्थितं धीर्यर्मुनिरुच्यते या सर्वत्र स्नेहस्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न देष्ट्रीं तस्य प्रज्ञां प्रतिष्ठिता यदा सहन्ते चार्यं कूर्मो अङ्गानि सर्वसे इन्द्राणि इन्द्रियार्थेभ्यस्तस्य प्रजा प्रतिष्ठिता विषया विनिर्वर्तते निर्हारस्य देहिने रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यत् तो हन्ति कौन्तेय पुरुषस्य विपाश्रिते इन्द्राणि प्रथमादीनि हरान्ति परसब्बं मन तानि सर्वाणि संयमस्युक्ते आसीतं मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायन्ते विषान्नपुंसं सङ्गस्ते पूष जायते सङ्गात् सञ्जायते कामं कामत् क्रोधभिजायते क्रोधात् मोहः भवति सम्मोहः सम्मोहात् स्मृतिविभ्रम स्मृतिर्भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति रागद्वेषविषयुक्तै विषयानि इन्द्रियाश्चरन् आत्मस्वैविधैर्यात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां हानिर्यस्योपजायते प्रसन्न चेदसोहासु बुद्धिर्प्रियवतिष्ठते नास्ति बुद्धिर्युक्तस्य न चायुक्तस्य भावना न चाभावयत् शान्तिशान्तस्य कुतः सुखम् इन्द्रियाणि हि चरतां यन्मनो अनुविधीयते तदस्य हृति प्रज्ञां वायुर्वाणौमिव भाससी तस्मादस्य महाभावो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रियार्थभ्यस्त प्रजा प्रतिष्ठिता यानि सा सर्वभूतानां तस्यां जागृति संयमी यस्यां जागृतभूतानि यानि सा पश्यते शृणु आपूर्यमाणमचलं प्रतिष्ठं समुद्रमापै प्रविशन्ति यद्वत् तद्वत् कामायं प्रविशन्ति सर्वे स शान्तिं प्राप्नोति न कामकामी विहाय कामान् सर्वान् उपसर्जति निःस्पृहः निर्ममो निरहङ्कार स शान्तिम् अधिगच्छति एषा ब्राह्म्यस्थितिः पार्थं न प्राप्य विमुह्यति स्थित्वा स्यामन्तकाले अपि ब्रह्मनिर्वाणं रक्षति। ओम तत्सत् इति श्रीमद् भगवद्गीता
उपनिषदेषु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्ण अर्जुन संवादे सांख्ययोगे नाम 23 अध्याय।